ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। ॐ तत्सत्। गुरुरे ब्रह्मा गुरुरे विष्णु गुरुरे देव महेश्वरः गुरुरेव परमब्रह्म तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं चराचरं तत्पदं दर्शितं तस्मै श्री गुरुवे नमः। ॐ अस्य श्रीमद्भगवद्गीता मालामन्त्रस्य श्रीभगवान् वेदव्यास ऋषिरनुष्टपछन्द श्रीकृष्ण परमात्मा देवता अशोचनं विशोचस्तं प्रज्ञावादंश्च भाषसे इति बीजम्। ॐ सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्ति अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शोच इति किलकम्। ॐ श्रीकृष्णप्रीत्यर्थं पाठे विनियोगम्। ॐ नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तत जयमुदीरयेत्। मूकं करोति वाचलं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ॐ ब्रह्मण्यदेवाय गोब्रह्मण्यहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमस्तु ते। श्रीमद्भगवद्गीता अथ गीता चतुर्थाध्याय ज्ञानयोग नमः। श्री भगवानुवाच न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धं कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परसंयतेन्द्रिय ज्ञानं लब्ध्वा परमे शान्तिम् अचिरेणाधिगच्छति। अज्ञ अश्रद्धानं च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं সংশয়াত্মানম। সরলার্থ ভগবান শ্রীকৃষ্ণ বলিলেন, এই জগতে জ্ঞানের মতো পবিত্র আর কিছু নেই। কর্মযোগী ব্যক্তি কর্মযোগের মাধ্যমে যথাকালে জ্ঞান লাভ করিয়া থাকেন। শ্রদ্ধাবান ব্যক্তি ইন্দ্রিয় সংযত করিয়া সেবা তৎপরতার সহিত যোগযুক্ত থাকিয়া কর্মের মাধ্যমে জ্ঞান লাভ করেন এবং জ্ঞান লাভ করিয়া তিনি অচিরেই পরম শান্তি প্রাপ্ত হন। যেই ব্যক্তি শ্রদ্ধাহীন, যেমন যিনি সংশয়ে পরিপূর্ণ, যার মনে শ্রদ্ধা নাই, তিনি জ্ঞান লাভ করিতে পারেন না। তার ইহলোক এবং পরলোক দুই ধ্বংসপ্রাপ্ত হয়। ওম গঙ্গা গীতা চ সাবিত্রী সীতা সত্তা প্রতিব্রতা ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী অর্ধমাত্রা চিতানন্দা ভবগ্নি ভ্রান্তিনাশিনী বেদত্রয়ী পরানন্দ তত্ত্বার্থজ্ঞানমঞ্জরি। ওম ইত্যেতনিং জপে নিত্যং নরহ নিশ্চলমানস জ্ঞানসিদ্ধিং লবণ নিত্যং তথান্তে পরমং পদম। হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে। ওম সর্বেষু মঙ্গল ভূয়াৎ সর্বে সন্তু নিরাময়া সর্বে ভদ্রাণি পশ্যন্তু মা কশ্চিৎ দুঃখ ভাগ ভবেত। জগতের সকল প্রাণী সুখে হোক, শান্তি লাভ করুক, কেউ যেন দুঃখ ভোগ না করে। ওম শান্তি ওম শান্তি ওম শান্তি।